श्रोतुं सुप्रदसायं विजेतुं वाचस्तां सम्मताः व्युत्पत्तिं परमां वाक्तुं अवधिं वाचः लब्धुं रसश्रोतसः भोक्तं स्वादुफलं च जीवनतरो यद्यस्ति ते कौतुकम् भोक्तं स्वादुफलं च जीवनतरो यद्यस्ति ते कौतुकम् तद्भ्राता शृणुराज शेखर कवे सुक्ति सुधा चंदिनी विना पवंदिर्न निपुणा सुदुषो रति कर्मणि। संप्रति शास्त्री तृतीय वर्षे व शास्त्री तृतीय वर्षीयाणां छात्राणां कृते सप्तमं पत्रं साहित्यम्। तत्र साहित्यस्य काव्यमीमांसा श्री कविराज श्री राजशेखरेण प्रणीता काव्यमीमांसा मया प्रस्तुत। काव्यमीमांसा मया पाठ्यते। तत्र किं नाम काव्यम्, प्रायः साहित्यदर्पणे सर्वे पठितवन्तः। सरलतमा काव्यपदस्य व्याख्या वर्तते तर्हि कवेः कर्म नाम काव्यम्, कवेः भावः नाम काव्यम्, काव्यस्य मीमांसा काव्यमीमांसा वैयाकरण। अतः मीमांसा इति पदम् सूत्रं निर्वचनं करोमि। यथा मीमांसा नाम जिज्ञासा, कथं यत् माने जिज्ञासायाम् इति वार्तिकसहकारेण मान बदान सन्ध्योदीर्घस्याभ्यासस्य सन्प्रत्यये स्वाधिकार्ये मीमांसा शब्दो भवति। मीमांसा इति एतस्मात् सनादिन्दा धातवः इति सूत्रेण धातुसंज्ञायां तदन्तरम् अप्रत्ययः, अयम् अप्रत्ययान्तः कश्चिदपि शब्दः स्त्रीलिङ्गे एव भवति। यथा मुमुक्षा विमुक्षा तथैव मीमांसा इति शब्दो निष्पद्यते। सम्प्रति अत्र राजशेखरेण प्रणीतायां काव्यमीमांसायां पञ्च अध्यायाः सन्ति। तत्र पञ्च अध्यायेषु कविरहस्यम् इति नामकः प्रथमः अध्यायः। श्रीराजशेखरः समाप्तिकां राजशेखरः पातंजल महाभाष्ये अपि भगवता पतंजलिना अथ इत्यनेन मंगलं कृतं। कथं यत् ओंकारश्चातुःशब्दश्च द्वावेतौ ब्रह्मणः पुराकण्ठं विद्वा विनियातौ तस्मात् मांगलिकौ उभौ, अथवा मम पापं गलयति नाशयति इति मंगलं अथ इति पदेन मंगलं करोति अपरोपि अर्थः वर्तते। अथ नाम केषाञ्चित् ग्रन्थानां प्रणयनं कृत्वा राजशेखरः अतः काव्यं मीमां शिष्यामहे इति कथयति। अथ नाम बालरामायण बालभारत कर्पूरमञ्जरी विद्यशाला पञ्जिका प्रणयन अनन्तरम् अतः एतस्मादेतोः काव्यं नाम लोकोत्तरं कवेः कर्म कुत्रचित् लिखितव्यम्
प्रगुणानुप्राणाजीवत् वर्णनानि पुनः कवे तस्य भावो अथवा कर्म कस्य भावो अथवा कर्म काव्यम् इत्यभिधीयते। इत्थं काव्यं मीमांसिष्यामहे। अग्रे लिखति यथा उपदिदेश कः श्रीकण्ठः श्रीनां शोभाकण्ठे यस्य स श्रीकण्ठः नाम देवाधिदेवः शिवः परमेष्ठी वैकुण्ठा विकुण्ठादिभ्यः चतुष्षष्टये शिष्येभ्यः इमां विद्याम् उपदिदेश। परमेष्ठी नाम ब्रह्मा विकुण्ठः नाम विगता कुण्ठा कुण्ठा नाम प्रतिबन्धिका शक्तिः यस्य स परमेष्ठी नाम ब्रह्मा विकुण्ठः नाम विष्णुः परमेष्ठी
प्रयुक्तवान् सः काव्यपुरुषः अष्टादश अधिकरणी दिव्येभ्यः काव्यविद्या स्नातकेभ्यः सप्रपञ्चम् उवाच प्रवाच नाम उपदिदेश दिवि भवाः दिव्याः दिवि भवाः दिव्याः सः
लक्षण षोडश उपमन्यु सप्तदश एवं कुचुकुमार अष्टादश एते अष्टादश सहस्राक्षात दय ते एते पृथक् पृथक् स्वशास्त्राणि वीरचयान् चक्रो इति इत्थंकारं प्रकीर्णत्वात् सा किञ्चित् काव्यमीमांसा चित्रोदारणैः गुरुभिः
इयं वर्तते इयं न काव्य मीमांसा काव्य विपत्ति कारण भवतु नाम लवीसी वर्तते वा कुर्वि चित्रोदाहरणे हि कुर्वि वर्तते किंतु ग्रंथेन मत अस्ते वर्तते सा द्वादशोत्तरम् द्वादशोत्तर द्वादशाधिक एक शतपृष्ठा इयं काव्य मीमांसा वर्तते अतः ग्रंथेन इयं काव्य मीमांसा लभीयसी वर्तते किंतु चित्रोदाहरणे हि इयं काव्य मीमांसा कुर्वि वर्तते इयं न काव्य मीमांसा यादृशी वर्तते सा काव्य मीमांसा काव्य व्युत्पत्ति कारणं वर्तते काव्य व्युत्पत्ति कारणं वर्तते यथा शिष्याणां हितं शिष्य हितं तस्मै शिष्य हिताय इयं वर्तते अग्रे चकथयति चित्रोदाहरणे गुरुवी ग्रन्थेन तु लभीयसी इयं नः काव्य मीमांसा काव्य व्युत्पत्ति कारणं अतः चित्रोदाहरणे हि नाम चित्राणि यानि उदाहरणानि चित्रोदाहरणानि चित्राणि